अयि सबलमुरारे पाणिजानुप्रचारैः किमपि भवनभागान् भूषयन्तौ भवन्तौ सलितचरणकञ्जौ मञ्जुमञ्जीरशिञ्जा श्रवणकुतुकभाजौ चेरतुश्चारुवेगात् मृदु मृदु विहसन्ता उन्मिषद्दन्तवन्तौ वदनपतितकेशौ दृश्यपादाब्जदेशौ भुजगलितकरान्ता व्यालगत्कङ्कणाङ्कौ मतिमहरतमुच्चैः पश्यतां विश्वनूनाम् अनुसरति जनौघे कौतुकव्याकुलाक्षे किमपि कृतनिनादं व्याहसन्तौ द्रवन्तौ वलितवदनपद्मं पृष्ठतो दत्तदृष्टि किमिव न विदधाते कौतुकं वासुदेव द्रुतगतिषु पतन्तावुत्थितौ लिप्तपङ्कौ विधिमुनिभिरपङ्कैः सस्मितं वन्द्यमानौ द्रुतमथजननीभ्यां सानुकम्पं गृहीतौ मुहुरपि परिरब्धौ द्राव्युवां चुम्बितौ च स्नुतकुचभरमङ्के धारयन्ती भवन्तं तरलमति यशोदा स्तन्यदादन्यधन्या कपटपशुपमध्ये मुग्धहासाङ्कुरन्ते दशनमुकुलहृद्यं वीक्ष्य वक्त्रं जहर्ष तदनुचरणचारी धारकै साकमारान् नलयत्यततिषु खेलन् बालचापल्यशाली भुवनशुकविडालन् वत्सकांक्षानुधावन् कथमपि कृतहासैर्गोपकैर्वारितो भूः हलधरसहितस्त्वं यत्र यत्रोपयातो विवशपतितनेत्रा तत्र तत्रैव गोप्यः विगलितगृहकृत्याः विस्मृतापत्यभृत्याः मुरहरमुहुरत्यन्ताकुला नित्यमासन् प्रतिनवनवनीतं गोपिका दत्तमिच्छन् कलपदमुपगायन् कोमलं क्वापि नृत्यन् सदय युवति लोकैरर्पितं सर्पिरश्नन् क्वचन नवविपक्वं दुग्धमप्यापि भस्वम् मम खलु बलिगेः याचनं जातमासाम् इह पुनरबलानाम् अग्रतो नैव कुर्वे इति विहितमतिः किं देवा सन्त्यज्य याञ्चां दधिघृतमहरस्त्वं चारुणाचोरणेन तव दधिघृतमोषे घोषयोषा जनानाम् अभजत हृदि रोषो नावकाशं न शोकः हृदयमपि मुषित्वा हर्षसिन्धौ न्यधास्त्वं समम शमय रोगान् वातगेहादिनाथ समम शमय रोगान् वातगेहादिनाथ अयि सबलमुरारे पाणिजानुप्रचारैः किमपि भवनभा